नमस्काराः बन्धवः। अद्य अस्माभिः एकः नवीनः पाठः प्रारभ्यते। विगते पाठे भूधातोः लुटि लकारे रूपाणि सर्वाणि साधितानि। अद्य लृटि लकारे रूपाणि अस्माभिः साधयिष्यन्ते। तत्र ग्रन्थकारः प्रक्रमते लृट् लकारं विधातुं सूत्रम् अस्ति लृट् शेषे च। अस्मिन् सूत्रे त्रीणि पदानि सन्ति। लृट् इति प्रथमैकवचनान्तं, शेषे सप्तम्येकवचनान्तं च इति अव्ययम्। अत्र केषां पदानाम् अनुवृत्तिरस्ति इति जिज्ञासायां वक्तव्यं। भविष्यति गम्यादयः इति सूत्रात् भविष्यति इति पदस्य अनुवृत्तिरस्ति। किंच सूत्रे शेषे इत्युक्तं तशेषः भवति उक्तात् अन्यः अर्थः। उक्तश्च अर्थः अत्र कः? तस्मात् सूत्रात् पूर्ववर्तिनि सूत्रे तुमुनणुलौ क्रियायां क्रियार्थायाम् इत्यत्र यदुक्तं क्रियार्थायां क्रियायां, तस्मात् यः अन्यः सः शेषपदार्थः अत्र ज्ञेयः। अर्थात् क्रियार्थायां क्रियायाम् असत्याम्। शेषे इत्यस्य अर्थो जातः। अवगतम्? उक्तः अर्थः अस्ति क्रियार्थायां क्रियायां पूर्वस्मिन् सूत्रे। तस्मात् अन्यः शेषः। तस्मात् अन्यः अर्थः कः? क्रियार्थायां क्रियायाम् असत्याम्। पूर्वसूत्रेण क्रियार्थायां क्रियायां सत्याम् एव तुमुनणुलौ धातोर्विहितौ भविष्यति काले तुमुन् प्रत्ययः भावे भवति। अव्ययकृतो भावे इत्युक्त्या तुमुनन्तस्य अव्ययत्वात् कृण्मेजन्तः इति सूत्रेण कृदियो मान्तः एजन्तश्च तदन्तम् अव्ययं भवति। तो तुमुन् अयं प्रत्ययः कृत अस्ति। स च अनुबन्धलोपे सति तुम् इति मान्तः अस्ति। तस्मात् तुमुन्नन्तं भवति अव्ययम्। यथा द्रष्टुं, गन्तुं, भोक्तुम् इत्यादि अव्ययकृतो भावे भवन्ति। तुमुन् प्रत्ययः भावे भवति। अणुल् च कर्तरि भवति। कर्तरिकृत् इति सूत्रेण। तो भावे कर्तरि च तुमुन् णुलौ भविष्यति अर्थे भवतः कदा? यदा क्रियार्था या क्रिया तद्वाचकं पदम् उपपदं भवति तदा। क्रियार्थायां क्रियायां सत्यां धातोः भावकर्त्रोः अर्थयोः तुमुनणुलौ प्रत्ययौ भवतः। उदाहरणं कृष्णं द्रष्टुं याति। अत्र द्वे क्रिये स्तः। एका दर्शनक्रिया, अपरा यानक्रिया। तत्र यानक्रिया दर्शनार्था वर्तते। किमर्थं याति? कृष्णं द्रष्टुं याति, कृष्णं द्रक्ष्यति। एतदर्थं याति। यानस्य उद्देश्यं किं? कृष्ण दर्शनम्।
कृष्ण कर्मकं दर्शनं गमन क्रियायाः उद्देश्यम् अस्ति। क्रिया अर्थः प्रयोजनं यस्याः सा क्रियार्था। एतादृशी या क्रिया तद्वाचको यो धातुः तदन्तं यत् तिङन्तं तत् उपपदं यस्य एवं भूतः अर्थः अस्ति याति इति उपपदे सति तत्र दृशधातोः तुमुन् प्रत्ययो भवति भावे। अतः कृष्णं द्रष्टुं याति एवं प्रयोगो भवति। अस्य अर्थः कः? कृष्णं द्रक्ष्यति इति प्रयोजनार्थं याति। कृष्ण कर्मक दर्शन प्रयोजनकं यानम् इत्यर्थः। तो तत्र या क्रियार्थायां क्रियायाम् इति उक्तिः अस्ति तस्य अभावः अत्र शेषपदार्थः। अतः शेषः इत्यस्य अर्थः अत्र जायते क्रियार्थायां क्रियायाम् असत्याम्। किं भवति? भविष्यदर्थात् धातोः लृट् लकारो भवति। भविष्यत्कालिकी या क्रिया तस्याः वाचको यो धातुः तस्मात् धातोर् लृट् लकारो भवति। किंच सूत्रे च इति पदम् अस्ति। तेन चेन कः अर्थः ग्राह्यः? उच्यते क्रियार्थायां क्रियायां सत्यां च। शेषपदेन क्रियार्थायां क्रियायां असत्याम् अयम् अर्थो गृहीतः। च शब्देन क्रियार्थायां क्रियायां सत्यां च अयमपि अर्थो ग्राह्यः। तेन अनेन सूत्रेण क्रियार्थायां क्रियायाम् असत्याम् अपि क्रियार्थायां क्रियायां सत्याम् अपि भविष्यति अर्थे धातोः लृट् लकारो विधीयते। भविष्यति अर्थे भवति लृट् लकारः। तो भविष्यतः द्वैविध्यम् अस्ति। एकं सामान्यं भविष्यत् अपरं च अनद्यतनं भविष्यत्। अनद्यतने भविष्यति पूर्वं लुट् लकारो विहितः। अनद्यतने लुट् इति सूत्रेण अनेन सूत्रेण सामान्य भविष्यति अर्थे लृट् लकारो विधीयते। सूत्रार्थावगमो जातः, अर्थः ज्ञातः सूत्रस्य, कापि शंका तु नास्ति। क्रियार्थायां क्रियायां सत्याम् अपि क्रियार्थायां क्रियायां असत्याम् अपि भविष्यत् कालिक क्रियावाचकात् धातोः लृट् लकारो भवति इति सूत्रस्य अर्थः फलितः। अग्रे ग्रंथकारेण उच्यते भविष्यदर्थात् धातुर्लिट् स्यात् लृट् स्यात् क्रियार्थायां क्रियायाम् असत्यां सत्यां च स्यः इट् भविष्यति। अत्र रूप सिद्ध्यर्थम अन्यस्य सूत्रस्य कापि अपेक्षा नास्ति। यानि यानि सूत्राणि पूर्वं व्याख्यातानि तैस्तैरेव सूत्रैः लृट् लकारगतानि रूपाणि साधयितुं शक्यन्ते। यथा सत्तार्थकात् भूधातोः भविष्यति अर्थे लृटि लकारे तस्य लकारस्य स्थाने प्रथम पुरुषैक वचन विवक्षायां तिबादेशे अनुबंध लोपे भू ति इति स्थिते टिपः सार्वधातुक संज्ञायां तिंशित सार्वधातुकम् इत्यनेन कर्तरि शप इति शप प्राप्तः तम बाधित्वा लृटि लकारे स्यतासि लृलुटोः इति सूत्रेण स्यः विकरणो भवति। स्ये विकरणे सति भू स्य ति इति रूपं जातं। स्यस्य आर्धधातुक संज्ञा भवति। आर्धधातुकं शेषः इति सूत्रेण सः स्य प्रत्ययः वलादिः स्वयम् अस्त्येव। अतः वलाद्यार्धातुकत्वात् तस्य
इडागमो भवति आर्धधातुकस्यैड्वलादे इति सूत्रेण इडागमे सति भू ईस्य ति इति रूपं जातम्। स्यः प्रत्ययः अस्ति आर्धधातुकसंज्ञकः तस्मिन् परे इगन्तम् अङ्गम् अस्ति भू इति तस्य सार्वधातुकार्धधातुकयोः इति सूत्रेण गुणो भवति ऊकारस्य ओकारः। तस्य ओकारस्य अचि इकारे परे अवादेशो भवति। अवादेशे कृते भव इष्यति इति रूपं जातम्। वर्ण सम्मेलने भविष्यति सकारस्य आदेश प्रत्यययोः इत्यनेन मूर्धन्यादेश मूर्धन्यषकारो भवति। प्रत्ययः वर्तते स्याः तस्य अवयवः यः शकारः सः इणः इकारात् परः अस्ति अतः तस्य मूर्धन्यादेशे कृते भविष्यति इति रूपम्। एवं द्विवचने लृटः स्थाने तसि भविष्यतः बहुवचने लृटः स्थाने धौ झकारस्य झोन्तः इति अन्तादेशे भविष्य अन्ति अतो गुणे इति पररूपे भविष्यन्ति। मध्यम पुरुषैक वचने सिपि भविष्यसि द्विवचने थसि भविष्यथस् सकारस्य ऋत्वे विसर्गे भविष्यथः बहुवचने थे भविष्यथ उत्तम पुरुषैक वचने मिपि भविष्यामि मि इति परे भविष्य इति यत् अदन्तम् अंगम तस्य दीर्घो भवति अतो दीर्घो यञ् यञ् आदौ सार्वधातुके परे अदन्ताङ्गस्य दीर्घः अदन्तम् अंगम अस्ति भविष्य। सूत्रे अंग संज्ञा विधायके तदादि ग्रहण बलात् यस्मात् भू धातोः यः प्रत्ययः मिप् प्रत्ययः विहितः तस्मिन् मिपि प्रत्यये परे स धातुः भू धातुः आदिः यस्य भू धातुः कस्य आदिः मिपि परे भविष्य इति समुदायस्य। अतः भविष्य इति समुदायः भवति अंगसंज्ञकः। तच्च अदन्तम् अस्ति अंगम् अतः भविष्य इति अदन्तस्य अंगस्य ययादौ सार्वधातुके परे ययादिः सार्वधातुकः अस्ति मिप् वस् मस् उत्तम पुरुषे त्रयः अपि प्रत्ययाः ययादयः सन्ति मकारोपि यञ् वकारोपि यञ् एवं मसि मकारोपि यञ्। तो मिति परे अपि वसि परे अपि मसि परे अपि भविष्य इति अंगस्य दीर्घो भवति अकारस्य दीर्घः आकारो भवति तर्हि रूपं जायते भविष्यामि भविष्यावः भविष्यामः। अत्र तु अत्यन्तं सुकरतया पूर्वोक्तैरेव सूत्रैः रूपाणि सर्वाणि संसाधितानि। एवं च लृटि लकारे रूपाणि सन्ति भविष्यति भविष्यतः भविष्यन्ति भविष्यसि भविष्यथः भविष्यथ भविष्यामि भविष्यावः भविष्यामः। अनन्तरं लोट् लकारस्य रूपाणि व्याख्यातुं प्रक्रम्यते। लोट् लकारः विधीयते तदर्थं सूत्रम् अस्ति लोट् च। अस्य अर्थः अस्ति विद्यादिषु अर्थेषु धातोर् लोट् स्यात्। धातोः इत्यस्य अधिकारः अस्ति प्रत्ययः परश्च इत्येतौ अपि अधिकारौ स्तः। येषु सर्वेषु सूत्रेषु लृट् शेषे च इत्यत्रापि। अस्मात् सूत्रात् पूर्वं सूत्रम् अस्ति विधि निमन्त्रणा मन्त्रणाधीष्ट सम्प्रश्न प्रार्थनेषु लिङ्। अस्मिन् सूत्रे लिङ् पदं विहाय अन्यस्य
प्रथमस्य पदस्य सप्तमी बहुवचनान्तस्य अनुवृत्तिः क्रियते विधि निमंत्रण आमंत्रणाधीष्ट संप्रार्थ प्रार्थनेषु इत्यस्य पदस्य अनुवृत्तिरस्ति। अतः सूत्रस्य अर्थो जाता है विद्यादिषु अर्थेषु। पूर्व सूत्रे ये अर्थाः उक्ताः तेषु सर्वेषु अर्थेषु विधि निमंत्रणं मंत्रणम् अधीष्टः संप्रश्नः प्रार्थनम् एषु अर्थेषु यथा लिंग लकारो भवति तथैव लोट च लोट लकारोपि भवति। विद्यादिषु अर्थेषु लकारद्वयं विहितम्। लिंग लकारः पूर्वसूत्रेण अनेन सूत्रेण लोट लकारः। विद्यादिषु अर्थेषु धातुर्लोट स्यात्। लोट लकारः प्रत्ययः अस्ति, प्रत्ययः धातोः परः भवति। किंच लोटो विधानार्थं द्वितीयम् अपि सूत्रं वर्तते आशिषि लिंग लोटौ। आशिषि इति सप्तम्येक वचनान्तं लिंग लोटौ इति प्रथमा द्विवचनान्तं लिंग च लोट च लिंग लोटौ। आशिषि अर्थे धातोः परौ लिंग लोटौ हेतौ प्रत्ययौ भवतः। आशिषि अर्थे पूर्व सूत्रेण विद्यादिषु अर्थेषु लोट विहितः। अनेन सूत्रेण आशिषि अर्थे लोट लकारोपि विहितः तथैव लिंग लकारोपि विहितः। अग्रे लोट लकारस्य रूपाणि तथैव साधनीयानि अस्माभिः यथा लटि लकारे रूपाणि साध्यन्ते। लट लकारे यादृशानि रूपाणि साध्यन्ते तादृशानि रूपाणि अत्र लोटि अपि साधयित्वा पश्चात् लोट प्रयुक्तानि अन्यानि कार्याणि वक्तव्यानि। प्रथमं यथा लटि तथा लोटि रूपाणि साधयन्तु। भूधातोः विद्यादिषु अर्थेषु आशिषि च अर्थे लोट च इति सूत्रेण आशिषि लिंग लोटौ इति सूत्रेण च लोट लकारः विधेयः लोट विहितः अनुबंध लोपे ल इति शिष्यते। भू ल इति स्थितौ लकारस्य स्थाने प्रथम पुरुषैक वचने तिवादेशे अनुबंध लोपे भू ति इति स्थितौ तिपः सार्वधातुक संज्ञायां कर्तरि शप इत्यनेन अत्र शप विधीयते। लुटि तु बाधकः आसीत् तासिः लृटि बाधकः आसीत् स्याः अत्र कोऽपि बाधको नास्ति। शप भवति अनुबंध लोपो भवति भू अ ति इति रूपं जायते। शप अपि षित्वात् सार्वधातुक संज्ञकः अस्ति अतः तस्मिन् सार्वधातुके परे भू इत्यस्य इगन्तस्य अंगस्य सार्वधातुकार्धधातुकयोः इत्यनेन गुणो भवति। उकारस्य ओकारः ओकारस्य अकारे परे अवादेशः अवादेशे कृते भवति इति रूपं सिद्धं। यथा लटि साध्यते तथैव रूपं सिद्धम्। अत्र लोट प्रयुक्तम् अधिकं कार्यम् इदानीं वक्तव्यम्। तदस्ति एरुः। अस्मिन् सूत्रे द्वे पदे स्तः एह उः। एह इति इ शब्दस्य षष्ठ्येकवचनान्तं स्थान षष्ठी तत्र वर्तते। एह इत्यस्य अर्थः अस्ति इकारस्य स्थाने। उः विधेयः अस्ति। उः उकारादेशः कर्तव्यः।
कस्य इकारस्य स्थाने उकारादेशः कर्तव्यः उच्यते लोट इकारस्य उः स्यात्। लोट लोटो लंगवत इति सूत्रात् लोटः इति पदम् अनुवर्तनीयम्। अतः लोटः अर्थात लोडादेशस्य लोटि तु लकारः एव शिष्यते तस्य तु इकारः नास्ति। लोटि इकारः नास्ति। इकारः कुत्र अस्ति? लोडादेशे। लोडादेशः यः तिः तत्र इकारः वर्तते। लोडादेशः यः सिः तत्रापि इकारः वर्तते। मिः तत्र इकारः वर्तते। शेषतु इकारस्य उः न भवति। तत्र अन्यत् कार्यं वक्ष्यति। मेः अपि इकारस्य उकारो न भवति। तत्रापि कार्यान्तरं विद्यते। परिशेषात् तेः इकारस्य अझेः इकारस्य च उकारो भवति। उकारादेशो भवति। तेः इकारस्य झेः इकारस्य। तो भवति इत्यत्र लोटः आदेशः यः तिः तस्य तेः यः इकारः तस्य इकारस्य स्थाने एरुः इति सूत्रेण उकारादेशो विधीयते। उकारादेशे कृते रूपं जातं भवतु। तो भवतु इति रूपं सिद्धम्। लडपेक्षया अत्र एतावान् एव विशेषः यत् अत्र एरुः इत्यनेन इकारस्य उकारो भवति। अन्या सर्वा प्रक्रिया लडबत् एव वर्तते। विद्यादिषु अर्थेषु इदं रूपं सिद्धं भवतु इति। किन्तु यदा अयं लोटलकारः आशिषि अर्थे विधीयते तदा तु अत्र अन्यत् अपि कार्यं कर्तव्यं भवति। तत् कार्यं किमस्ति? उच्यते तुह्योस्तातं आशिष्यन्यतरस्याम्। अत्र सूत्रे कियन्ति पदानि सन्ति? कानि कानि पदानि सन्ति? अन्वेषणीयानि तानि। तुह्योः इति षष्ठी द्विवचनान्तम् एकं पदं। तातं प्रथमैकवचनान्तम्। आशिषि सप्तम एकवचनान्तम्। अन्यतरस्याम् अव्ययम्। तुह्योः तु शब्दस्य हि शब्दस्य च स्थाने तु शब्दः अस्ति। तेः इकारस्य उकारे कृते भवतु इत्यत्र। भवतु इत्यत्र यः तु शब्दः तस्य तु शब्दस्य स्थाने किंच हेः हि शब्दस्य स्थाने। हि शब्दः द्रष्टुं शक्यते मध्यम पुरुषैकवचने। तत्र सेः प्रत्ययस्य स्थाने आगामि सूत्रेण सेर्ह्यपि च इत्यनेन हि आदेशो भवति। सेः स्थाने हि। तस्य हेः स्थाने अपि। तोः स्थाने हेश्च स्थाने किं भवति? तातं अयम् आदेशो भवति। तोः स्थाने अपि तातं भवति। हेः स्थाने अपि तातं भवति। स्थानिद्वयं वर्तते। आदेशः एक एव वर्तते। उभयोः आदेश स्थानिनोः स्थाने एक एव आदेशो भवति। तोः स्थाने अपि तातं भवति। हेः स्थाने अपि तातं भवति। प्रथम पुरुषैकवचनम् अस्ति तुः। मध्यम पुरुषैकवचनम् अस्ति हि। तयोः स्थाने तातं भवति। कदा? आशिषि अर्थे। यदा लोट लकारः आशिषि आशीर्वादे अर्थे विधीयते तदा।
आशिषि अर्थे विहितो यह लोट तस्य लोटः स्थाने प्रथम पुरुषैक वचने यह तुः मध्यम पुरुषैक वचने यह हि तयोः स्थाने तातं आदेशो भवति अन्यतरस्यां भवति विकल्पेन भवति वा भवति भवति अपि न भवति अपि तेन आशिषि रूपद्वयं जायते विधौ विद्यादिषु एकम एव रूपम आशिषि रूपद्वयम् एकम तातंगंतम अपरम त्वंतम तु अंतः यस्य तत्त्वंतम रूपद्वयम् लोट तुह्योस्तातंग आशिष्यन्यतरस्याम आशिषि तुह्योस्तातंग वास्यात् अयं सूत्रार्थः अत्र अनुवृत्तिः नास्ति कस्यचन शब्दस्य सूत्रे यानि पदानि तैरेव पदैः अर्थः परिपूर्णो भवति आशिषि अर्थे विहितो यः लोट लकारः तस्य लोटः आदेशौ यौ तुहि तयोः तुह्योः स्थाने तातंग आदेशो वा विकल्पेन भवति अनेकाल्त्वात् सर्वादेशः प्रश्नः अस्ति अयं तातंग आदेशः ययोः स्थानिनोः स्थाने विहितः तयोः स्थानिनोः कस्य भवति अन्त्यस्य भवति सर्वादेशो वा भवति तातंग अनेकाल अस्ति तर्हि अनेकाल्त्वात् अनेकालशित सर्वस्य इत्यनेन सर्वादेशः अपि प्राप्तः किंच तातंग ङित् वर्तते नकारस्य तत्र इत्संज्ञा अस्ति नकारस्य इत्संज्ञा कारणात् तातंग ङित् अस्ति ङ इत् यस्य स ङित् ङित् यः आदेशः सः अनेकालः सन्नपि अन्त्यस्यैव भवति इति ङिच्च इति सूत्रं वदति ङिच्च इति परिभाषया अयं तातंग आदेशः अन्त्यस्य प्राप्नोति तोः अन्त्यः उकारः हेः अन्त्यः इकारः तयोः अन्त्ययोः स्थाने प्राप्नोति अतः अयं प्रश्नः अस्ति किम् अयम् आदेशः अनेकाल्त्वात् सर्वादेशो भवति आहोस्वित् ङित्वात् अन्त्यस्य स्थाने भवति इति अस्य प्रश्नस्य समाधानाय ग्रंथकृता विशेष रूपेण उक्तम् अनेकाल्त्वात् सर्वादेशः अर्थात न तो ङित्वात् अन्तादेशः यद्यपि तातंग आदेशः ङित् अस्ति तथापि अयम् अन्तादेशो न भवति अपितु अनेकाल्त्वात् सर्वादेश एव भवति पूर्णस्य तोः स्थाने पूर्णस्य हेः स्थाने अयम् आदेशो भवति परन्तु कथम् इदं वचनम् अस्माभिः स्वीकरणीयम् ङिच्च इति सूत्रं तु अपवादो वर्तते अनेकालशित सर्वस्य इत्यस्य अलोन्त्यस्य इत्यस्य अपवादः अस्ति अनेकालशित सर्वस्य तस्यापि अपवादः अस्ति ङिच्च इति अतएव ङिच्च इति सूत्रस्य वृत्तौ किं लिखितं वर्तते ङित् अनेकाल अपि अन्त्यस्यैव स्यात् ङित् यः आदेशः सः यद्यपि अनेकाल भवतु नाम तथापि अनेकाल्त्वात् सर्वादेशो न भवति अपितु
सर्वादेशं बाधित्वा अपवादत्वात् अन्त्यस्यैव भवति। यथा अनङ् आदेशः, अवङ् आदेशः, आनङ् आदेशः। अनङ् आदेशो भवति, अस्ति अनङ् आदेशः, केन सूत्रेण विधीयते? अनङ् आदेशः अनङ् सौ सख्युः अंगस्य अनङ् आदेशो भवति। सखी शब्दस्य भवति अनङ् आदेशः। सौ परे सखा इति रूपं सिद्ध्यति। सौ परे सखी शब्दस्य अनङ् आदेशे ङित्वात् अनङ् अपि अनेकाल वर्तते, परन्तु अनेकाल्त्वात् सः सर्वादेशो न भवति, अपितु ङित्वात् अन्त्यस्य, सखेः अन्त्यः कः? इकारः। तस्य इकारस्य स्थाने अनङ् आदेशो भवति। अनङि अन इति अवशिष्यते, सखन इति जायते। उदा दीर्घे सकार लोपे नकार लोपे सखा इति रूपं सिद्ध्यति। सखा सखायौ सखाय। एवं अवङ् भवति। अवङ् स्फोटायनस्य गो अग्रम गवाग्रम सोपि ङित्वात् अन्त्यस्य भवति, न तु अनेकाल्त्वात् सर्वादेशो भवति। अवङ् अपि अनेकाल वर्तते, परन्तु अनेकाल्त्वे सत्यपि सर्वादेशो न भवति, अपितु ङित्वात् अन्त्यादेशो भवति। एवमेव आनङ् ऋडितो द्वन्द्वे आनङ् आदेशो भवति, सोपि सर्वादेशो भवति। यदा अनेकालश्चित सर्वस्य इत्यस्य अपवादः अस्ति ङिच्च इति, तदा सर्वादेशं बाधित्वा अत्र ङित्वात् अन्त्यादेशः एव स्यात् तातङ् आदेशः इति वक्तुम् उचितं। कथम् उक्तम्? अनेकाल्त्वात् सर्वादेशः इति। अपवादस्तु बलवान् भवति सर्वेभ्यः विधिभ्यः परनित्यान्तरङ्गापवादानाम् उत्तरोत्तरं बलीयः। परात् नित्यं बलवत्, नित्यात् अंतरंगम बलवत्, अंतरंगात् अपि अपवादो बलीयान्। अपवादस्तु परनित्यान्तरंगेभ्यः सर्वेभ्यः बलवत्तमः भवति। बलवत्तमः सर्वान् बलवतः अपि बाधते इति लोक प्रसिद्धिरस्ति। तो तर्हि कथम उक्तम अनेकाल्त्वात् सर्वादेशः इति स्वस्य वचनस्य रक्षायाम् आचार्यैः अग्रे व्याख्यायते।